कवचं श्रीराघवेन्द्रस्य यतीन्द्रस्य महात्मनः वक्ष्यामि गुरुवर्यस्य वाञ्छितार्थप्रदायकम्। ऋषिरस्यापणाचार्यः छन्दोनुष्टुप् प्रकीर्तितम् देवता श्रीराघवेन्द्र गुरुरिष्टार्थसिद्धये। अष्टोत्तरशतं जप्यं भक्तियुक्तेन चेतसा उद्यत्प्रद्योतनद्योत धर्मकूर्मासने स्थितम्। खद्योतनद्योत धर्मकूर्मासने स्थितम् धृतकाषाय वसनम् तुलसीहारवक्षसम्। दोर्दण्डविलसद्दण्ड कमण्डलविराजितम् अभयज्ञानमुद्राक्षामालालोककराम्बुजम्। योगीन्द्रवन्द्यपादाब्जम् राघवेन्द्र गुरुं भजे शिरो रक्षतु मे नित्यम् राघवेन्द्रोऽखिलेष्टदः। पापाद्रिपाटने वज्रः केशने रक्षतु मे सदा क्षमासुरगणाधीशो मुखं रक्षतु मे गुरुः। हरिसेवालब्ध सर्वसम्पत्पालं ममावतु देवस्वभावोऽवतु मे दृश्यो तत्त्वप्रदर्शकः। इष्टप्रदाने कल्पद्रुः श्रोत्रे श्रुत्यर्थबोधकः भव्यस्वरूपो मे नासां जिह्वां मेवतु भव्यकृत्। हास्यं रक्षतु मे दुःख स्थूलसङ्घ्नाग्निचर्यकः सुखधैर्यादिसुगुणो भ्रुवो मम सदावतु। कोष्ठौ रक्षतु मे सर्वग्रहनिग्रहशक्तिमान् उपप्लवो ददेशेतुर्दन्तान् रक्षतु मे सदा। निरस्तदोषो मे पातु कपोलौ सर्वपालकः निरवध्य महावेशः कण्ठं मेवतु सर्वदा। कर्णमूले तु प्रत्यद्धि मूकत्वाकरवान् मम परवादिजये पातु हस्तौ सत्तत्त्ववादकृत्। करौ रक्षतु मे विद्वत्परिज्ञेय विशेषवान् वाग्वैखरी भव्य शेषजयी वक्षस्थलं मम। सची संतान संपत्ति भक्ति ज्ञानादिवृद्धिकृत् स्तनौ रक्षतु मे नित्यं शरीरावज्यहानिकृत्। पुण्यवर्धन पादाब्जाभिषेक जलसञ्चयः नाभिं रक्षतु मे पार्श्वौ युनदीतुल्य सद्गुणः। पृष्ठं रक्षतु मे नित्यं तापत्रय विनाशकृत् कटिं मे रक्षतु सदा वन्द्या सत्पुत्रदायकः। जगनं मेवतु सदा व्यङ्ग्यस्वङ्गसमुद्धिकृत् गुह्यं रक्षतु मे पापग्रहारिष्टविनाशकृत्। भक्तागविध्वंसकर निजमूर्तिप्रदर्शकः मूर्तिमान् पातु मे रोमं
राघवेन्द्रो जगद्गुरु सर्वतन्त्र स्वतन्त्रो सौजानुनी मे सदावतु जङ्घे रक्षतु मे नित्यं श्रीमद्वमतवर्धनः जङ्घे रक्षतु मे नित्यं श्रीमद्वमतवर्धनः विजयीन्द्रकराब्जोत्थ सुधीन्द्रवरपुत्रकः गुल्फो श्रीराघवेन्द्रो मे यतिराट् सर्वदावतु पादौ रक्षतु मे सर्वभयहारी कृपानिधिः ज्ञानभक्तिसुपुत्रायुर्यस्य श्रीपुण्यवर्धनः करपादाङ्गुली सर्व ममावतु जगद्गुरुः प्रतिवादि जयं स्वान्त वेदचिह्नादरो गुरुः नखानवतु मे सर्वान् सर्वशास्त्रविशारदः अपरोक्षीकृतश्रीशः प्राच्यां दिशि सदावतु सदक्षिणे चावतु मां समुपेक्षित भावजः अपेक्षिता प्रदाता च प्रतीच्यामवतु प्रभुः दया दाक्षिण्य वैराग्य वाक्पाटवमुखाङ्कितः सदोदीच्यामवतु मां शापानुग्रहशक्तिमान् निखिलेन्द्रियदोषष्णो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु ममाष्टाक्षरमनूदितम् आत्मात्मीयाघारासिघ्नो मां रक्षतु विदिक्षु च चतुर्ना च पुमर्थानां दाता प्रातः सदावतु सङ्ग्रामेवतु मां नित्यं तत्त्ववित् सर्वसौख्यकृत् मज्जाग्ने गम्य महिमा मां रक्षतु महायशः मृतपोता प्राणदाता सायज्ञे मां सदावतु वेदिस्थपुरुषोज्जीवी निसीधे पातु मां गुरुः वेदिस्थपुरुषोज्जीवी निसीधे पातु मां गुरुः वह्निस्तमालिकोद्धत्ता वह्नितापात् सदावतु समग्रटीका व्याख्याता गुरुर्मे विषयेवतु कान्तारेवतु मां नित्यं भाट्टसङ्ग्रहकृद्गुरुः सुधा परिमलो धत्ता स्वच्छन्दस्तु सदावतु राजचोरविषव्याधि यादो वन्यमृगादिभिः अपस्मारापहर्तानः शास्त्रवित् सर्वदावतु गतौ सर्वत्र मां पातु परिषदर्थकृद्गुरुः ऋग्वाख्यानकृदाचार्यः स्थितौ रक्षतु मां सदा मन्त्रालय निवासी मां जाग्रत्काले सदावतु न्यायमुक्तावलीकर्ता स्वप्ने रक्षतु मां सदा मां पातु चन्द्रिका व्याख्याकर्ता सुप्तो हि तत्त्वकृत्
सुतन्त्रदीपिकाकर्ता मुक्तो रक्षतु मां गुरुः गीतार्थसङ्ग्रहकरः सदा रक्षतु मां गुरुः श्रीमद्वमत दुग्धाभिचन्द्रोऽवतु सदा नघः श्रीमद्वमत दुग्धाभिचन्द्रोऽवतु सदा नघः इति श्रीराघवेन्द्रस्य कवचं पापनाशनम् सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनम् य इदं पठेत् नित्यं नियमेन समाहितः अदृष्टिः पूर्णदृष्टिः चादेडमूकोऽपि वाक्पतिः पूर्णायुः पूर्णसम्पत्ति भक्तिज्ञानाभिवृद्धिकृत् पीत्वा वारिनरो येन कवचेनाभिमन्त्रितम् जहाति कुक्षिकान् रोगान् गुरुवर्यप्रसादतः प्रदक्षिण नमस्कारान् गुरुर्वृन्दावनस्य यः प्रदक्षिण नमस्कारान् गुरोर्वृन्दावनस्य यः करोति परया भक्ता तदेतत् कवचं पठन् पङ्गुः पूनिच्च पौगण्डः पूर्णाङ्गो जायते ध्रुवम् शेषाच्च कुष्ठपूर्वाच्च नश्यन्त्य मयराशयः अष्टाक्षरेण मन्त्रेण स्तोत्रेण कवचेन च वृन्दावने सन्निहितमभिषच्च यथाविधिः यन्त्रे मन्त्राक्षराण्यष्टौ विलिख्यात प्रतिष्ठितौ षोडशैरुपचार्यैश्च सम्पूज्य त्रिजगद्गुरुम् अष्टोत्तरशताख्याभिरर्चयेत् कुसुमादिभिः फलैश्च विविधैरेव गुरोरर्चां प्रकुर्वतः नामश्रवणमात्रेण गुरुवर्यप्रसादतः भूतप्रेतपिशाचार्याः विद्रवन्ति दिशो दश पतदे तत्रिकं नित्यं गुरोर्वृन्दावनान्तिके दीपं संयोज्य विद्यावान् शुभासु विजयी भवेत् राजचोरमहाव्याघ्र सर्पनक्रादिपीडनात् कवचस्य प्रभावेन भयं तस्य न जायते सोमसूर्योपरागादि काले वृन्दावनान्तिके कवचादित्रिकं पुण्यमपणाचार्यदर्शितम् जपेद्यः सधनं पुत्रान् भार्यान् च सुमनोरमाम् ज्ञानं भक्तिं च वैराग्यं मुक्तिं मुक्तिं च शाश्वतम् सम्प्राप्य मोदते नित्यं गुरुवर्यप्रसादतः सम्प्राप्य मोदते नित्यं गुरुवर्यप्रसादतः सम्प्राप्य मोदते नित्यं गुरुवर्यप्रसादतः।